नमस्ते वार्ता संस्कृतं प्रति स्वागतं यमत्र रेश्मा अथो प्रमुखः वार्ताः भारते चतुर्विंशति होराभ्यन्तरे एकाशीति सहस्राधिकाः जनाः रोगग्रस्ताः अभवन् आहत्य आशिषे राष्ट्रे रोगग्रस्तानां संख्या चतुर्नवतिसहस्रोत्तर त्रिषष्टिलक्षम् अधिगता गत चतुर्विंशति होराभ्यन्तरे उपपञ्चनवतिसहस्रं जनाः मृत्युमुपगताः साम्प्रतं सप्तदशोत्तर द्विसहस्राधिक द्विचत्वारिंशत् सहस्रोत्तर नवलक्षं जनाः चिकित्सायां विद्यन्ते शेषे विश्वे कोरोना बाधितानां संख्या अतिवर्धते वैश्विक स्तरे रोगग्रस्तानां संख्या चतुश्चत्वारिंशत् लक्षोत्तर कोटिद्वयम् अधिकता सप्तचत्वारिंशत् उत्तर पञ्चषष्ट्यधिक कोटिद्वयाधिकाः जनाः एतावता रोगविमुक्तिं प्राप्तवन्तः अधिकाः कोरोना रुग्णाः अमेरिका राष्ट्रे भवन्ति यूएस राष्ट्रपतिः डोनाल्ड ट्रम्पः तस्य पत्न्यै च कोरोना अनुरोगः स्थिरीकृतः मुख्योपदेष्टा होप् हिक्साय च कोरोना स्थिरीकृता आसीत् तदनु प्रवृत्तायां संशोधनायां एताभ्यः कोरोना स्थिरीकृता ट्रंप वर्यः स्वयं ट्विटर द्वारा विषयमं सूचितवान् अद्य गांधीजयन्ती दिवसः शान्तेः सत्याग्रहस्य च शक्तिः वैदेशिकानां पराजयभूतं समरजीवनं वर्धते महात्मा गांधीवर्यस्य मम जीवनमेव मम सन्देशः इति सधैर्यं गांधिना कथितम् वार्ताः विस्तरेण लेसर नियंत्रित टांग वेदः मिसाइल परीक्षणे भारतदेशस्य सफलता प्राप्ति सुदीर्घदूर मिसाइलस्य परीक्षणं भारतसेनाय शक्तिं प्रददाति महाराष्ट्र राज्ये अहमदनगरे केकेएमबीटी अर्जुन टांगतः रक्षा अनुबंधन विकसन संघटनेन परीक्षणं कृतं सेप्टेंबर मासस्य द्वाविंशत्यां प्रवृत्ते परीक्षणे च सफलमवाप्तोत् भारतं गतदिने ब्रह्मोस अस्त्रमपि सफलतामवाप्तो आसीत् राष्ट्रपति उपराष्ट्रपति प्रधानमंत्री प्रभृतिभ्यः यात्रायै निर्मितं एयर इंडिया वन इति विमानं देहलीं संप्राप्तम् अस्त्र प्रदर्शनादि सुविधाः सन्ति विमाने अस्मिन् अमेरिका राष्ट्रस्य एयर फोर्स वन इति विमान सदृश्यं वर्तते विमानमिदम् राष्ट्रपतिः प्रधानमंत्री तथा उपराष्ट्रपतिः आदयानां च यात्रायै विशिष्टतया निर्मितं भवति एयर इंडिया वन इति विमानम् भारतं प्रति विमानस्य अस्य प्रथमयात्रा पाकिस्तान राष्ट्रस्य व्योममार्गे द्वारा आसीदिति विषयकं श्रद्धावहं वर्तते अट्टद्वयं विद्यमानं विमानस्य द्वितीय अट्टके भविष्यति राष्ट्रपतेः यात्रा विमानाभ्यन्तरे उपविश्य राष्ट्रम् अभिसंबोधनं कर्तुं शक्यते अतिप्रचुर प्रकारेण वार्ता संवाद सज्जीकरणानि शल्यक्रियादि चिकित्सा सौकर्याणि व्योमपदात् इंधन पुनपूरणम् आदयाः सुविधाः विद्यन्ते विमाने अस्मिन् अणुविस्फोटनमपि तरणं कर्तुं शक्यते इदं विमानाय आतुरालय वार्तामेलन कोष्ठादि सौकर्यैः साकमेव बोइंग 77 इति विमानम् एयर इंडिया प्राधिकरणेन सज्जीकरिष्यति वाईफाई शस्त्रप्रतिविधान सौकर्याणि अपि एतस्य वैशिष्ट्यं वर्तते वार्तादलं जनम् राष्ट्रान्तरीय भारत वैज्ञानिकानां शिखर समावेशः अद्य प्रधानमन्त्रिणा श्रीमता नरेन्द्र मोदी वर्येण उद्घोष्यन्ते दृश्यपरिषदा सह सायं सार्धषड्वादने उद्घाटन कार्यक्रमः भविष्यति विदेशेषु विद्यमानानां भारतीय गवेषकानां तथा विद्यार्थीनां च सहभागत्वे वैभव नामक शिखर समावेशः करिष्यते शिखर समावेशाय प्रतीक्षमाणो वर्तते इति प्रधानमन्त्रिणा सामूह्य माध्यमेषु स्वान्तः प्रकटनं कृतम् अभ्यन्तराद्भुतमिति विशेष्यमाने अटल सुरंगस्य उद्घाटनं श्वः प्रधानमन्त्रिणा श्रीमता नरेन्द्रमोदिना करिष्यते प्रातः दशवादने सुरंगः राष्ट्राय समर्पिष्यते भूमिशास्त्र प्रतिकूलतामधृत्य दशवर्षाणि स्वीकृत सुरंगस्य निर्माणं प्रवृत्तम् रक्षामन्त्रालयस्य अधीनस्थं राष्ट्रसीमा संघेन पदद्रयं सुविजयेन निर्मिता अस्ति भूतपूर्व प्रधानमंत्री अटल बिहारी वाजपेयी महोदयस्य स्मरणार्थमेव रोहतांग सुरंगाय अटल टनल इति नामकरणं प्रदत्ता आसीत् अतिशैत्यं सुरंगाभ्यन्तरे विद्यमान दुर्बल पाषाणाः एवं दुर्घटतायां विद्यमान भूप्रकृतिः आदि नैकाः प्रतिसन्धयः अभिमुखीकृत्य आसीत् पद्धत्याः अस्याः परिसमाप्तिं सञ्जातम् अस्य नूतन सुरंगस्य उद्घाटनात् परं सैनिकानां तथा अत्र निवसन् जनानां यात्राक्लेशतायै विरामः भविष्यति द्विशताधिक त्रिसहस्रं कोटि रूप्यकाणि व्ययीकृत्य भवति मार्गस्य अस्य निर्मितिः मनाली ले स्थानयोः मिदः चतुर्सप्ततित्र चतुर्शत किलोमीटर दैर्घ्यं विद्यमान मार्गस्य उद्घाटनेन दैर्घ्यमिदं षड्चत्वारिंशत् किलोमीटर इति न्यूनीकरिष्यति सम्पूर्णतया न्यू ऑस्ट्रियन टनलिंग प्रकारेण भवति सुरंगस्य निर्मितिकरणं प्रवृत्तम् होरायाम् 80 किलोमीटर एव सुरंगान्तरे वेगपरिधिः वर्तते किमपि वातावरणेषु प्रतिदिनं 3000 यानेभ्यः अस्मिन् मार्गद्वारा यात्रां कर्तुं शक्यते
द्विसहस्रतम वर्षस्य जून तृतीय दिनांगे वाजपेयी वर्यः पद्धतिरियम् उत्कृष्टम् बोर्डर रोड संघटनाय आसीद् पद्धतेः उत्तरदायित्वम् एकादशोत्तर द्विसहस्रतमे वर्षे मार्गस्य अस्य प्रारम्भः प्रवृत्तः वार्तादलं जनम् शाखा बीजानि उपयुज्य महात्मा गांधी वर्यः समादरं प्रदत्तवान् कलाकारः डाविंजी सुरेशः नवदश विभागस्य बीजानि उपयुज्य महात्मा गांधी वर्यस्य चित्रमेकं निर्मितवान् अयम् सरल जीवन से प्रतिरूप आसीत् प्रधानमंत्री चरह लाल बहादुर शास्त्री वर्यः इति प्रधानमंत्री नरेंद्र मोदी वर्यः अवोचत् राष्ट्रस्य अभिवृद्धाय आसीत् लाल बहादुर शास्त्री वर्यस्य जीवनम् सप्तदशोत्तर शततमे जन्मवार्षिके दिने प्रधानमंत्रिणा ट्विटर माध्यमे इत्थम् अलिखत् भारताय शास्त्रिणा प्रदत्तानि योगदानानि कृतज्ञतापूर्वकं स्मरामि इति च प्रधानमंत्री अकथयत् प्रातः लाल बहादुर शास्त्री वर्यस्य समाधिस्थाने समागतः प्रधानमंत्री पुष्पाञ्जलिं च समर्पयत् भारते चतुर्विंशतिहोराभ्यन्तरे एकाशीतिसहस्राधिकाः जनाः रोगग्रस्ताः अभवन् आहत्य अशेषे राष्ट्रे रोगग्रस्तानां संख्या चतुर्नवतिसहस्रोत्तर त्रिषष्टिलक्षम् अधिगता गतचतुर्विंशतिहोराभ्यन्तरे उपपञ्चनवतिसहस्रं जनाः मृत्युमुपगताः साम्प्रतं सप्तदशोत्तर द्विसहस्राधिक द्विचत्वारिंशत्सहस्रोत्तर नवलक्षं जनाः चिकित्सायां विद्यन्ते समये त्रिपञ्चाशत् लक्षाधिकाः जनाः एतावता रोगविमुक्तिं प्राप्तवन्तः अशेषे विश्वे कोरोना बाधितानां संख्या अतिवर्धते वैश्विक स्तरे कोरोनाग्रस्तानां संख्या चतुर्चत्वारिंशत् लक्षोत्तर कोटिद्वयम् अधिगता सप्तचत्वारिंशत् उत्तर पञ्चषष्ट्यधिक कोटिद्वयाधिकाः जनाः एतावता रोगविमुक्तिं प्राप्तवन्तः अधिकाः कोरोना रुग्णाः अमेरिका राष्ट्रे भवन्ति अत्र चतुर्नवतिसहस्रोत्तर चतुर्सप्ततिलक्षं जनाः रोगग्रस्ताः अभवन् रूस् राष्ट्रे अपि रोगग्रस्तानां संख्यायां वर्धना प्रदर्शिता यूएस राष्ट्रपति डोनाल्ड ट्रंप तस्य पत्नी च कोरोना अनुरोग स्थिरीकृत मुख्योपदेष्टा होप हिक्साय च कोरोना स्थिरीकृत आसीत् तदनु प्रवृत्त संशोधनाय मेधाभ्य कोरोना स्थिरीकृत ट्रंप वर्यः स्वयं ट्विटर द्वारा विषयममं सूचितवान् संस्कृत काव्यलोके कैरलीय कवीनां महत्वपूर्ण योगदानं सुविदमेव तत्र कविना श्रीमद नारायण भट्टतिरिणा विरचितानि काव्यानि संस्कृत विद्यम् आह्लादकरणी भवन्ति तस्य उपविशं काव्येषु शूर्पणखा प्रलापमिति काव्यं किञ्चित् विशिष्टं प्रददाति तदधिकृत्य अस्मान् बोधयति तञ्जावूरु शास्त्रमानित विश्वविद्यालयस्य आचार्यः कण्णन् वैद्यः पश्यामः तावत् मनीषिणा विरचिताः एकविंशति प्रबन्धाः बहूनां जनानां श्रुतिपथं नारोहन्ति तस्मिन् प्रबन्धसमाहारे शूर्पणखाप्रलापं नाम चित्रकाव्यम् अधिकृत्य किञ्चिदिव पश्यामः इदानीम् एकदा रविचाक्यर् इति ख्यातः श्रीनारायणभट्टत्रिणः मित्रवरः कञ्चित् नूतनं प्रश्नं कृतवान् यत् वाल्मीकीये रामायणे आदिकाव्ये आरण्यकाण्डे लक्ष्मणेन शूर्पणखायाः कर्णनासिकयोः छेदनं कृतम् इति यत् वर्णितं तत् समीचीनं परन्तु तदनन्तरं सैव नैरुतचक्रवर्तिनः प्रासादमासाद्य स्वयमेव सर्वं वृत्तान्तं तस्मै निवेदयामास इति यत् उक्तं तत् कथं शक्यं यतः नासिकया विना अनुनासिकशब्दानां प्रयोगः असम्भवः एव रामस्य आदेशेन लक्ष्मणेन पाप नासिकाकृत्तरं कृतम् इति सर्वानपि शब्दान् नासिकया विना वक्तुं न पारयामः एतत् श्रुत्वा महाकविः नारायणभट्टद्रिः शूर्पणखाप्रलापः नाम चित्रकाव्यं निरनुनासिकप्रबन्धं रचयामास एतच्च गद्यपद्यनिश्चितं चम्पूकाव्यम् अनुनासिकरहितं नासिकासहायेन विना सम्पूर्णं पठितुं पारयामः उदाहरणतया एकं श्लोकं पश्यामः हा हा राक्षसराजदुष्परिभवग्रस्तस्य धिक्ते भुधा विद्युज्जिह्व विपत्तिरेव सुकरा क्षुद्रप्रतापत्वया धर्तापत्रप पश्य पश्य सकलैः चक्षुर्भिरेदादृशीः जाता कस्यचिदेव तापसशिशोः शस्त्र तवैव स्वसा इति शम् चन्द्रोपरितले रोवरं प्रेष्य गवेषणानि आरब्धुं संयुक्त अरब राष्ट्रेण पद्धतीनां समारम्भः कृतः
पूर्णतया यूएई राष्ट्रे निर्मीयमान रोवराय राशिद इति नामकरणम् अकरोत्। वार्ता संस्कृतमत्र सम्बद्धते।